श्रीगणेशाय नमः। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च
नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः
न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति
हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे
जानकी हृदयत्राणो कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः
विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु।
प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री हनुमत् स्तोत्र। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति हनुमद्देवार्पणमस्तु।